ँ रक्ता करक्तवर्ण आत्मनेत्र सुहास्य वदन कन्द्रा कोऽपि समाला दण्डकमण्डल त्रैपुण्ड्यालयिता त्रैलोक्यपालक श्रीश्वरायक भक्तवसर कलियुगे श्री स्वामी दा, समरतावता प्रदारकपाइमा ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्ति द्वन्द्वा

गुरु साक्षात् पर ब्रह्म तस्मै श्री गुरवे नमः महाराज यद् प्रतिष्ठम आज पवित्र परम स्ना श्री सद्गु स्वामी समर्थमतान समर्पया घृतस्नान समर्पया सकल पूजा सर्वोपचाराथे गंद पुष्पयाचाराथे रातना पूर्वाग

अतो देवा अवन्तु न यतो वेष्ण मेर्चाक्रमेद्वया सप्त नामादि वेदा वेष्ण मेचाक्रमे वेदा पदम सगळम चुळे थिरे पदा विच विष्ण अद विष्णु धार विक्षुरमाणे यतो योगदा स्पसे इन्द्र सयो दशका तृष्णो परमापदं सदा पशयन्ति सूर्या देवि चतुरा च दमस विपन्नाम जाग्रवास इन्द्र दे वेषायता परः परम् ओ देव स्व त्वा सवितु प्रश्मेष्णो आ्या पुष्णो सा व्या वर्चस श्रीसेना यो रभुव स्वा अमृता अभिषे कस्तु शान्तिपोष्ठे सुष्टितासु ओ शान्ति शान्ति शान्ति, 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 शान्ति कुर् कुर्पूर गौरम् करुणावतारम् संसारसार भुजयेन्द्रारम् सदा वसन्ति भुजारविन्दे भवं भवामि चैत्रं नमामि श्री सद्गुरु स्वामी समर्थमाराधेवताभ्यो नमः कर्पूरनिराजनम् सङ्ग ये स्वामे प्रचोदयात् श्री सद्गुरु स्वामे समर्च मारा देवताम्यो न मन्त्रपुष्पाञ्जलि समर्पयामि स्वामी समर्धमारा देवताभ्यो नमः प्रार्थना पूर्व नमस्कारं करोमि हरि ओं तत्स हरि ओं तत्स हरि ओम् तत्स आरा श्री स्वामी समरत जय जय स्वामी समरत श्री स्वामी समरत जय जय स्वामी समरत